श्रीगणेशाय नमः। अथ श्री मत्स्य स्तोत्र। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां। नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो। सर्वे लीलावतारास्ते भूतानां भूतिहेतवः। ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं। न ते रविन्दाक्षपदोपसर्पणं मृषा भावेत् सर्वसुहृत्प्रियात्मनः। यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां। नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो। सर्वे लीलावतारास्ते भूतानां भूतिहेतवः। ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं। न ते रविन्दाक्षपदोपसर्पणं मृषा भावेत् सर्वसुहृत्प्रियात्मनः। यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां। नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो। सर्वे लीलावतारास्ते भूतानां भूतिहेतवः। ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं। न ते रविन्दाक्षपदोपसर्पणं मृषा भावेत् सर्वसुहृत्प्रियात्मनः। यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां। नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो। सर्वे लीलावतारास्ते भूतानां भूतिहेतवः। ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं। न ते रविन्दाक्षपदोपसर्पणं मृषा भावेत् सर्वसुहृत्प्रियात्मनः। यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां। नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो। सर्वे लीलावतारास्ते भूतानां भूतिहेतवः। ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं। न ते रविन्दाक्षपदोपसर्पणं मृषा भावेत् सर्वसुहृत्प्रियात्मनः। यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां। नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो। सर्वे लीलावतारास्ते भूतानां भूतिहेतवः। ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं।
नौतेरविन्दाक्षपदोपसर्पणम् मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं नौतेरविन्दाक्षपदोपसर्पणम् मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं नौतेरविन्दाक्षपदोपसर्पणम् मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं नौतेरविन्दाक्षपदोपसर्पणम् मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं नौतेरविन्दाक्षपदोपसर्पणम् मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं नौतेरविन्दाक्षपदोपसर्पणम् मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते
भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न ते रविन्दाक्षपदोपसर्पणं मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न ते रविन्दाक्षपदोपसर्पणं मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न ते रविन्दाक्षपदोपसर्पणं मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न ते रविन्दाक्षपदोपसर्पणं मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न ते रविन्दाक्षपदोपसर्पणं मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न ते रविन्दाक्षपदोपसर्पणं मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर
भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न ते रविन्दाक्षपदोपसर्पणं मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न ते रविन्दाक्षपदोपसर्पणं मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न ते रविन्दाक्षपदोपसर्पणं मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः। ॐ नूनं त्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न ते रविन्दाक्षपदोपसर्पणं मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सताम् अतिदृशो यद् वपुरद्भुतं हि नः।